श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 870तमः सर्गः। निकुम्भं निहतं श्रुत्वा कुम्भं च विनिपातितं रावणः परमामर्षि प्रज्ज्वालानलो यथा। नैरृतः क्रोधशोकाभ्यां द्वाभ्यां तु परिमूर्च्छितः खरपुत्रं विशालाक्षं मकराक्षम् अचोदयत्। गच्छ पुत्र मयाज्ञप्तः बलेनाभिसमन्वितः राघवं लक्ष्मणं चैव जहितांश्च वनौकसः। रावणस्य वचः श्रुत्वा शूरमानी खरात्मजः बाढमित्यब्रवीद्धृष्टः मकराक्षो निशाचरः। सोऽभिवाद्य दशग्रीवं कृत्वा चापि प्रदक्षिणं निर्जगामगृहात् शुभ्रात् रावणस्याज्ञया बली। समीपस्थं बलाध्यक्षं खरपुत्रोऽब्रवीदिदं रथश्चानीयतां शीघ्रं सैन्यं चाहूयतां त्वरात्। तस्य तद्वचनं श्रुत्वा बलाध्यक्षो निशाचरः स्यन्दनं च बलं चैव समीपं प्रत्यपादयत्। प्रदक्षिणं रथं कृत्वा आरुरोह निशाचरः सूतं सञ्चोदयामास शीघ्रं मे रथमावह। अथ तान् राक्षसान् सर्वान् मकराक्षोऽब्रवीदिदं यूयं सर्वे प्रयुध्यध्वं पुरस्तान्मम राक्षसाः। अहं राक्षसराजेन रावणेन महात्मना आज्ञप्तः समरे हन्तुं तावुभौ रामलक्ष्मणौ। अद्य रामं वधिष्यामि लक्ष्मणं च निशाचराः शाखामृगं च सुग्रीवं वानरांश्च शरोत्तमैः। अद्य शूलनिपातैश्च वानराणां महाचमूं प्रदहिष्यामि सम्प्राप्तः शुष्केन्धनमिवानलः। मकराक्षस्य तच्छ्रुत्वा वचनं ते निशाचराः सर्वे नानायुधोपेताः बलवन्तः समागताः। ते कामरूपिणः सर्वे दंष्ट्रिणः पिङ्गळेक्षणाः मतङ्गा इव नर्दन्तः ध्वस्तकेशा भयानकाः। परिवार्य महाकायाः महाकायं खरात्मजम् अभिजग्मुस्ततो हृष्टाः चालयन्तो वसुन्धराम्। शङ्खभेरीसहस्राणाम् आहतानां समन्ततः क्ष्वेलितास्फोटितानां च ततः शब्दो महान् अभूत्। प्रभ्रष्टोऽथ करात्तस्य प्रतोदः सारथेस्तदा पपात सहसा चैव ध्वजस्तस्य च रक्षसः। तस्य ते रथयुक्ताश्च हया विक्रमवर्जिताः चरणैराकुलैर्गत्वा दीनाः सास्रमुखाययुः।
प्रवाति पवनस्तस्मिन् सपांशुः खरदारुणः निर्याणे तस्य रौद्रस्य मकराक्षस्य दुर्मतेः तानि दृष्ट्वा निमित्तानि राक्षसा वीर्यवत्तमाः अचिन्त्य निर्गताः सर्वे यत्र तौ रामलक्ष्मणौ घनगजमहिषाङ्गतुल्यवर्णाः समरमुखेष्वसकृद्गदासि भिन्नाः अहमहमिति युद्धकौशलास्ते रजनिचराः परितः समुन्नदन्तः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 870तमः सर्गः।